सर्वात्तस्वादिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते नेत्राजमनीयं गिरिशेः कन्नकनीलतुकोंडि लक्ष्मी नारायणाभ्या नमः उमामहेश्वराभ्या नमः वाणीहिनगर्भाभ्या नमः शशिभद्राभ्या नमः अरुणधि वशिष्ठाभ्या नमः श्री सीतारामाभ्या नमः आदित्यादिनवग्रहदेवताभ्याय नमो नमः बोधिभो ब्रह्मस्वरूपेण सर्वेषां हृदये संस्थिताः ఒక్కసారి మీ ఇంటి దేవుడికి నమస్కారం చేసుకొని ఇక్కడ మాతకు నమస్కారం చేయండి इष्टदेवताभ्याय नमो नमः कुलदेवताभ्याय नमो नमः स्थानदेवता श्री महामातृदेवताभ्याय नमो नमः बोधिभो ब्रह्मस्वरूपेण सर्वेषां हृदये संस्थितः आजम्य प्राणानायभ्यः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमो नमः विष्णवे नमः मत्सोदराय त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः वज्राभय नमः दामोदराय नमः कृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः नारसिंहाय नमः